Hello, hi to everyone. I welcome you all to my channel Mantro. Today I am here with Sri Bhuvaneshwari Stotram. This stotra arose from the discussion of God Shiva and Goddess Parvati. It is said that Sri Bhuvaneshwari Devi controls all three worlds. Everything comes under her divine power. Let's start. अष्टसिद्धिदरं लक्ष्मी अरूपा बहुरूपिणी त्रिशूलभुक्कुरा देवी पाशाङ्कुशविदारिणी खड्गकेटधरा देवी खण्डनी चक्रधारिणी षोडशी त्रिपुरा देवी त्रिरेखा परमेश्वरी कौमारी पिङ्गला चैव वारिणी जगन्मोहिनी दुर्गा देवी त्रिगन्धा च नमस्ते शिवनायका एवं चाष्टशतनामं च श्लोके त्रिनयभावितम् भक्तये पडे नित्यं दारिद्र्यं नाश्यति निश्चयम् एकः काले पडे नित्यं धनधान्यसमाकुलम् द्विकाले यः पडे नित्यं सर्वशत्रुविनाशनम् त्रिकाले यः पडे नित्यं सर्वरोगहरं परम् चतुःकाले पडे नित्यं प्रसन्नं भुवनेश्वरी इति श्रीरुद्रयावले ईश्वरपार्वतीसंवादे श्रीभुवनेश्वरी स्तोत्रं सम्पूर्णम्. If you have liked this video, please do subscribe and turn on the notification.